ीनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं श्रौत्रार्थितीचणैर्वण्णैर् महर्षिभिरहर्षितं कौस्तुभ्यमानोक्तगुणो इदानीं ह्यः वयम् आङ्गियुद्धे इति सूत्रपर्यन्तं दृष्टवन्तः। अन्तिमं वयम् आङ्गियुद्धे इति सूत्रं पठितवन्तः। तत्र आहूयन्ते अस्मिन् इति आहवः इति उदाहरणं। तत्र आहवः इति शब्दः तत्र अस्ति। आङ्-उपसर्गपूर्वक ह्वेञ्धातोः तत्र यदि तत्र युद्धे अर्थे गम्यमाने युद्धार्थे गम्यमाने तत्र किं भवति इति उक्तं प्रत्ययः भवति, धातोः सम्प्रसारणं च भवति इति उक्तं। तावत्पर्यन्तम् अस्माकं ह्यस्तनविषयः अस्ति। तदनन्तरं विषयस्य अनुवर्तनमस्ति निपानमाहावः इति अग्रिमं सूत्रम्। निपानमाहावः अत्र निपानम् इति प्रथमान्तम्, आहवः इति प्रथमान्तम् इति शब्दद्वयम्। अत्र एवमस्ति। निपानम् इत्यर्थे जलाधारः। निपानम् इत्युक्ते आङ्गपूर्वक ह्वे धातु तस्य सम्प्रसारणम्, अप्पु प्रत्ययः, उकारस्य वृद्धि इत्यादि निपातनं भवति। तत्र अर्थः यदि जलस्य आधारः निपानम् इत्युच्यते। निपानम् इत्युच्यते यत्र कुत्रापि एवं जलपानादि व्यवस्था भवति खलु। यथा उष्णकालेषु मार्गे कुत्रचित् एवं बृहत् पात्रेषु जलं स्थापयति, तत्र जलपानस्य व्यवस्था भवति। तादृशस्थानस्य निपानम् इति व्यवहारः। यथा निपिबन्त्यस्मिन्निति निपानम् उदगाधारः इत्यर्थः। यथा हिंदी भाषायां प्याऊ इत्यादि शब्दानां प्रयोगः भवति। जलवितरणकेन्द्रम् इति जलपानजलस्य यत्र व्यवस्था भवति तदेव निपिबन्ति अस्मिन् निपानम् उदगाधार उच्यते इति अस्ति। यदस्य निपिबन्त्यस्मिन् निपानम् उदगाधार उच्यते इति तत्र काशिकायां तस्य शब्दस्य विषये विवरणं दत्तमस्ति। तत्र निपादनार्थम् इदं सूत्रम्। निपानम् इति प्रथमा एकवचनम्, आहावः इति प्रथमा एकवचनं, ह्वः सम्प्रसारणम्, अप् कृत् इति सर्वं यथा पूर्वम् अत्रापि भवति। प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरि च कारके संज्ञायाम् इति तदपि यथा पूर्वं भवति। तदनन्तरं तत्र सूत्रार्थः दत्तः अस्ति। आङ् पूर्वस्य ह्वयतेः धातोः सम्प्रसारणम्, अप्रत्ययः, वृद्धिश्च निपात्यते, निपानं चेत् अभिधेयं भवति। यदि निपानम् इत्यर्थे अभिधेये यदि तत्र अभिधेयं भवति, निपानम् इत्यर्थः यत्र अभिधेयः भवति तत्र तस्मिन् अर्थे किं भवति इत्युक्तम् आङ् पूर्वस्य ह्वयतेः धातोः सम्प्रसारणं भवति। तस्मात् धातोः अप् प्रत्ययः भवति। सम्प्रसारणं भूत्वा यः उकारः भवति तस्य उकारस्य वृद्धिः भवति इति विषयत्रयम् अत्र निपात्यते इति विषयः। विषयत्रयं निपात्यते अत्र। एवमस्ति। वयं पश्यामः तत्र शब्दः अस्ति
आहावः इति उदाहरणमस्ति। अत्र अत्र काशिकाकारस्य विवरणे किञ्चित् इतोपि तत्र दत्तमस्ति। पश्यतु, आहावः पशूनाम् इति उदाहरणम्। इत्युक्ते कूप उपसरेषु यः उदगाधारः तत्र हि पानाय पशवः आहूयन्ते इति तस्य अर्थः। अर्थात् पशूनाम् आहावः इति तत्र शब्दवाक्यम् उदाहरणं दत्तं। कूप उपसरेषु, यदा कूपः वा तस्य पार्श्वे यत्र उदगाधारः भवति, अत्र उदकं स्वीकृत्य स्थापयन्ति एक पात्रे वा कुत्रचित् ट्याङ्क् मध्ये वा कुत्रचित्, तत्र पानाय पशवः आहूयन्ते इत्यर्थे एवं प्रयोगः भवति। तत्र पश्यामः शब्दस्य निष्पत्तिः कथं भवति इति पश्यामः। शब्दनिष्पत्तिः पूर्वम् अस्माभिः दृष्टम्, एवमेव अस्ति। पश्यतु, अत्रापि आ उपसर्गपूर्वक ह्वेञ् धातु, ह्वे धातोः आदे च उपदेशे अशिति इति सूत्रेण आत्वं भवति। तर्हि आ ह्वा अप्पु प्रत्ययः इति भवति। तत्र अप्पु प्रत्ययः भवति। ह्वा धातु उपकूप जलाशय इत्यर्थे किं भवति? निपानम् आहावः इति अप्पु प्रत्ययः इति अकारः अभवत्। द्वितीय स्टेप् मध्ये संप्रसारणम् अभवत्। आ ह उ आ अ इति संप्रसारणम् अभवत्। संप्रसारणोत्तरं तत्र किं भवति? संप्रसारणोत्तरम् अत्र किञ्चित् भेदः भवति। अत्र उकारस्य किं भवति? वृद्धि भवति इति अस्ति। अत्र उ अस्ति, ह अनन्तरम् औ इति भवति। उकारस्य वृद्धि भवति, उकारस्य वृद्धि भवति। तर्हि एवं भवति। पश्यतु, तर्हि अप् प्रत्ययः निपात्यते, प्रथम स्टेप् मध्ये अस्माभिः दृष्टं। द्वितीय स्टेप् मध्ये संप्रसारणम् अस्ति, द्वितीयं सोपानं। तृतीयं तत्र किं भवति? वकारस्य संप्रसारणानन्तरं प्राप्तस्य उकारस्य वृद्धिः भवति। तर्हि तत्र किं भवति? इदानीं वयं पश्यामः, एतद् योजयामः। तर्हि किं भवति? आहौ इति भवति। आहौ, आहौ एकक्षणं, तत्र संप्रसारणात् पूर्वस्य उकारस्य वृद्धि औकारः, तर्हि निपादनेन आहौ इति भवति। एकक्षणं, एवं भवति। आहौ इति भवति। आहावः इति अस्ति। एकक्षणं, मम कश्चन संशयः अस्ति। बालमनोरमायाम् एकवारं पश्यामि। आहाव इति निपात्यते। निपादनं चेत् वाच्यमित्यर्थः, निपानं चेत् वाच्यमित्यर्थः। अत्र वस्तुतः निपातितमित्येव अस्ति। अहं पश्यामि तत्र उकार यत्र उकारः अपि अस्ति, आकारः अपि अस्ति। ह्वा इत्यस्य तस्य मिलित्वा तत्र औकारः तस्मिन् स्थाने इति दृश्यते। अन्यत् किमपि सूत्रं तु तत्र न दृश्यते। एकक्षणं पश्यतु, अत्र आ हौ आ अ इति भवति। तर्हि एतयोः द्वयोः स्थाने तत्र वृद्धिः इति दृश्यते। कारणम् अन्यत् तत्र किमपि सूत्रं तत्र नास्ति, निपातितमस्ति। कारणं प्रक्रिया मध्ये पुनः आहाव, इदानीम् आहौ आ इति भवति। आ, एकक्षणम्, इतः औकारस्य किं भवति? आवादेशः, आवादेशः भवति। तत्र एषः आकारः मध्ये दृश्यते। अहं पश्यामि एतत् एतेन सहैव तत्र उ अनन्तरम् आ इति मिलित्वा औ इति तत्र वृद्धिः भवितुम् अर्हति। कारणम् अन्यत् किमपि तत्र किं संप्रसारणाच्च इति तु
आ उ आ संप्रसारणाच्च इति रैट् ओके एकक्षणम् एक स्टेप् मया लिखितं नास्ति अत्र एकक्षणम् आ ह उ आ संप्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः तर्हि क्षम्यताम् एक स्टेप् मम न आगतमत्र आ ह उ अनन्तरम् आ इदानीम् अभवत् इदानीं पश्यतु तत्र उ इत्यस्य औकारादेशः वृद्धि वृद्धि अपि निपातितमस्ति आ ह औ आ मिलित्वा आहौ आ इदानीम् एकक्षणम् इदानीं आवादेशः आ हा व प्रातिपदिकं भवति तस्मात् सुप्रत्ययरुक्ते विसर्गे आहावः इति तत्र उदाहरणं भवति निपानमाहावः इदानीं पश्यतु भवन्तः पुनरेकवारं पश्यामः वयं प्रथमम् आ ह्वा आ अनन्तरं प्रथमम् अप्पु प्रत्ययः निपातितः तदनन्तरं सम्प्रसारणं निपातितं सम्प्रसारणं यदा भवति सम्प्रसारणाच्च इति सूत्रेण अत्र पूर्वरूप एकादेशः आ ह उ आ इति अभवत् उकारस्य वृद्धि आ वृद्धि निपातितमस्ति अनेनैव सूत्रेण अत्र अनेन सूत्रेण विषयत्रयं निपातितम् एकं तु अप् प्रत्ययः द्वितीयं तु उत्वं सम्प्रसारणं तृतीयं तु तस्य वृद्धि तर्हि तृतीयम् आह वृद्धि औ आ आहौ आ तत्र यचो यवायावः इति आवादेशः तर्हि आहाव तस्मात् प्रातिपदिकात् सुप्रत्यये रुत्वे विसर्गे आहावः इति तत्र रूपसिद्धिः भवति इति तत्र एतस्य प्रक्रिया भवति एतत् भवद्भिः ज्ञातं स्यात् इति मन्ये इदानीं पूर्वं कृतम् अस्माभिः तदेव अस्ति परन्तु अत्र वृद्धि अधिकतया अत्र अस्ति पूर्व उदाहरणे वृद्धि नासीत् इति भेदः आहावस्तु निपातनं स्यात् उपकूप जलाशये इति तत्र तस्मिन् विषये दत्तमस्ति भवन्तः अत्र द्रष्टुं शक्नुवन्ति आहाव शब्दस्य अर्थः तत्र एवमस्ति आहावस्तु निपानं स्यात् उपकूप जलाशये उपकूप इति कूप इव तत् तावदेव कूप इव विशालाकारः न भवति तादृशम् इत्यर्थः तादृश जलाशयः आहावस्तु निपानं यदा तस्य समीपस्थ जलाशयः इत्यपि भवति तत्र उपकूपः अथवा जलाशयः एतादृश अर्थः तत्र तस्य अस्ति आहावः इति निपानम् इति भवति वस्तुतः निपानम् इति वयं जानीमः एतत् नगरेषु ग्रामेषु सर्वत्र एतादृशी व्यवस्था भवति विशेषतया उष्णकाले जलपानस्य व्यवस्था भवति तद् वस्तुतः इदानीम् आधुनिककाले निपानम् इति तद् निपानम् इत्युच्यते यदा प्याव् इति यत् उच्यते तत् तावदेव अस्ति तत्र वक्तव्यं तदनन्तरम् अग्रिमं सूत्रं पश्यामः भावे अनुपसर्गस्य इति अग्रिमं सूत्रं भावे अनुपसर्गस्य इति सूत्रं तत्र अस्ति अग्रे तत्र किमस्ति भावे अनुपसर्गस्य इत्यत्र एवमेव विषयः समानः अनुवृत्तिः अस्ति तत्र भावे इति प्रथमं पदम् अनुपसर्गस्य इति द्वितीयं पदं भावे इति सप्तम्यन्तं न उपसर्गस्य न उपसर्गः अनुपसर्गः तद् भवन्तः जानन्ति तत्र ऋदोरप् इति सूत्रात् अप् इति अनुवर्तते ह्वः इति अनुवर्तते सम्प्रसारणम् इति अनुवर्तते कृत् इति अनुवर्तते एतत् सर्वं तत्र अनुवृत्तिः भवति अर्थात् भावार्थे उपसर्गरहितस्य अनुपसर्गस्य ह्वयतेः अनुपसर्गस्य ह्वयतेः इत्युक्ते उपसर्गरहितस्य ह्वेन धातोः सम्प्रसारणम् अप् प्रत्ययः भवति कदा भावे अभिधेये भावार्थे विवक्षिते यत्र भावार्थः भवति तत्र भावार्थस्य विवक्षा यत्र भवति तत्र तादृशसन्दर्भे ह्वे धातोः ह्वेन्यधातोः तदेव ह्वयतेः अनुपसर्गस्य ह्वयतेः सम्प्रसारणम्
प्रत्ययश्च भवति भावे अभिधेये इति। तत्र उदाहरणं तत्र दत्तमस्ति हवः इति रूपं तत्र दत्तमस्ति। हवः हवः इति तत्र एवमेव यदा अर्थः तु तस्य भावः एव ह्वे तत्र आह्वाने ह्वेञ् धातुः अस्ति खलु, हेञु धातोः तस्य भावार्थः तत्र अस्ति, भावार्थे इति तत्र अस्ति। कारणम् एतत् पूर्वमपि अस्माभिः दृष्टं, तदेव अस्ति रूपं, तत्र अधिकभेदः नास्ति, समानमेव भवति। ह्वे धातु अनुपसर्गरहितं हवे हवे सुहवं शूरमिन्द्रम् इत्यादि कुतश्चित् उदाहरणमस्ति। कुत्रत्य उदाहरणम् इति न ज्ञायते, परन्तु काशिकाकारः तत्रमेक उदाहरणं दत्तमस्ति। अत्र पश्यामः, एतस्मिन्नपि पश्यामः किं दत्तमस्ति इति। निपानमाहावः आङ्पूर्वसेति हनश्च, तत्र तावदेव भावे अनुपसर्गस्य इति सूत्रस्य बालमनोरमायां तथा किमपि विवरणं नास्ति, एतावदेव अस्ति। तर्हि पश्यामः, प्रक्रिया तु भावे अर्थे तत्र प्रक्रियायां किमपि नास्ति। यदा ह्वा आ इति भवति, सम्प्रसारणं भवति चेत् एवं भवति, क व आ सम्प्रसारणाच्च इति एतद् भवति। तत्र पूर्वरूप एकादेशः भवति, उ भवति, सम्प्रसारणाच्च इति। तदनन्तरं एवं प्रक्रिया भवति। रैट्, भवन्तः द्रष्टुं शक्नुवन्ति, यदा ह उ आ इति भवति, अनन्तरं ह उ आ भवति चेत् हु आ भवति। हु आ भवति चेत् तस्य गुणः भवति, तस्य गुणः भूत्वा तत्र गुणः भवति चेत् हो आ इति भवति। हो आ इति भवति चेत् तस्य एचो यवायावः इति अवादेशे हव इति रूपं भवति। हव इति प्रातिपदिकं भवति, तस्मात् सुप्रत्ययरुक्ते विसर्गे हवः इति रूपं भवति। हवः इति शब्दः भवति, हवार्थकः शब्दः। आह्वानम् इत्यादि अर्थे, भावार्थे तत्र हवः इति तत्र शब्दः भवति इति एतस्य उदाहरणमस्ति। तावदेव तत्र विवरणमस्ति। अग्रे वयं गच्छामः। इदानीम् एतस्य ह्वेञ् धातोः विषयः अत्र समाप्तः। प्रतिपदविधिः अस्ति सर्वत्र, एकैकं विषयं स्वीकृत्य आचार्यः एकैकं सूत्रं कृतवान् अस्ति। अग्रिमं सूत्रमस्ति हनश्च वथः इति। अग्रिमं सूत्रं हनश्च वथः इति अस्ति। हन् धातोः विषयः, इदानीं पर्यन्तं हेञ् धातोः विषयः आसीत्, इदानीं हन् धातोः विषयः अस्ति। अत्र हन् धातोः विषये प्रतिपाद्यते। हनः च वथः इति त्रिपदं सूत्रम्। हनः च वथः इति त्रिपदं सूत्रम्। भावे इति अनुवर्तते। तत्र भावे अनुपसर्गस्य इति पूर्वसूत्रात् सूत्रद्वयं, सूत्रं पूर्णं, भावे अनुपसर्गस्य इति, भावार्थे उपसर्गरहितस्य हन् धातोः इत्यर्थः। अप्पु प्रत्ययः अप्पु प्रत्ययविधायकं सूत्रं कृत् इति च अनुवर्तते। एवं तस्य अनुवृत्तिः अस्ति। भावे अनुपसर्गस्य अनन्तरं अप् अनन्तरं कृत् इति सर्वस्यापि अत्र अनुवृत्तिः भवति। अन्य सर्वम् अधिकाराः यथा पूर्वं तत्र अधिकाराः भवन्ति। भाषिका हन्तेः धातोः अनुपसर्गे भावे अर्थे विवक्षिते अप् प्रत्ययः भवति। तत्सन्नियोगेन च वधादेशः स च अन्तोदात्तः। अत्र एकः स्वरविधिरपि अस्ति, अन्तोदात्तविधिरपि अस्ति। किं किम् उक्तमस्ति इति पश्यतु। हन् धातु उपसर्गरहितः हन् धातु, तस्मात् भावे अर्थे गम्यमाने अप्पु प्रत्ययः भवति। तत्सन्नियोगेन अप्पु प्रत्ययस्य सन्नियोगेन किं भवति?
हन इत्यस्य स्थाने वध आदेशः भवति। हन धातोः वध आदेशः च भवति। स वधादेशः स च अन्तोदात्तः भवति। स शब्दः वधादेशः इति वध इति अन्तोदात्तः भवति। अन्तोदात्तः भवति। तत्र उदात्तः भवितुम् अर्हति, तर्हि तत्र निवृत्त्यर्थं तत्र तत्र उदात्त निवृत्तिस्वरेण अप उदात्तत्वं भवति इति स्वरविषये इदानीम् अहं न प्रतिपादयामि अधिकं। तत्र अन्तोदात्तः भवति इत्येव अस्ति। तर्हि किं किम् उक्तम्? अप् प्रत्ययः वधादेशः हन् धातोः। तर्हि वधः इति रूपं भवति। मनोरमा सिद्धान्तकौमुदी अनुपसर्गाद् हन्तेः भावे अप् स्यात् वधादेशः च अन्तोदात्तः इति एतावत्पर्यन्तम् अस्ति। वधेन दस्युम् इति तत्र एकं मन्त्रभागः तत्र उक्तः अस्ति। ऋग्वेदस्य मन्त्रः अस्ति सः। वधेन दस्युम् इति ऋग्वेदस्य कश्चन मन्त्रभागः। तद् किमर्थं दत्तमस्ति इत्युक्ते स्वरप्रदर्शनाय तद् दत्तमस्ति। स्वरप्रदर्शनाय तत्र दत्तमस्ति। तत्र चकारग्रहणमस्ति सूत्रे। चकारग्रहणेन तत्र एवमस्ति, चाद् घञ् इत्यपि अस्ति सिद्धान्तकौमुद्यां। चाद् घञ् अपि भवति। अर्थात् तत्र चकारग्रहणात् तत्र किं भवति? अप् प्रत्ययः भवति, चकारग्रहणेन खञ् प्रत्ययः अपि भवति इत्यर्थः। खञ् प्रत्ययः भवति चेत् तत्र दत्तमस्ति अप् प्रत्ययस्य संनियोगेन वधादेशः भवति। खञ् प्रत्ययः भवति चेत् तत्र वधादेशस्य विषये तत्र दत्तं नास्ति। इत्युक्ते तत्र तस्य आशयः तथा तत्र नास्ति। चकारो भिन्नक्रमत्वात् न आदेशेन सम्बध्यते इति अस्ति। चकारः भिन्नक्रमः अस्ति, स्वतन्त्रतया अस्ति। तस्मात् तस्य आदेशेन सह सम्बन्धः नास्ति। आदेशेन सह सम्बन्धः नास्ति। आदेशेन सह सम्बन्धः नास्ति इत्युक्ते वधादेशः तत्र न भवति। यदि खञ् प्रत्ययः भवति तर्हि तत्र वधादेशः न भवति। तस्मात् भिन्नं रूपं भवति। तत्र खातः इति रूपं भवति। तत्र एवं द्विधा रूपाणि भवन्ति। हन् धातु अप् प्रत्ययः तस्य संनियोगेन वधादेशः भवति, तर्हि वधः इति एकं रूपं भावार्थे। हन् धातु तस्मात् सूत्रे यत् चकारग्रहणमस्ति तेन चकारग्रहणेन यदि खञ् प्रत्ययः भवति चेत् तत्र घातः इति रूपं भवति। एवं तत्र हन् धातोः भावार्थे रूपद्वयमस्ति। वधः इत्यपि रूपमस्ति, घातः इत्यपि रूपमस्ति भावार्थे। वधः अनन्तरं घातः इति रूपद्वयं। प्रक्रियां पश्यामः। हन् धातु प्रसिद्धधातुः अस्ति, भवन्तः जानन्ति हन्ति। तस्मात् तत्र साक्षात् वयं प्रक्रियां प्रति गच्छामः। हन् धातु, हन् धातोः प्रथमं किं भावार्थे अनेन सूत्रेण अप् प्रत्ययः भवति। अप् प्रत्ययः भवति चेत् अप् प्रत्ययस्य संनियोगेन हन् इत्यस्य किं भवति? कः आदेशः भवति? वध आदेशः भवति। वध आदेशः भवति। वध आदेशः भवति चेत् हन अनन्तरं वध आ इति पश्यतु। वध आ इत्युक्ते प्रातिपदिकं किं जातम् इदानीं? वध इति प्रातिपदिकं। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे तत्र वधः इति सिद्धरूपं भवति। वधः वधस् वधः इति सिद्धरूपं भवति। तत्र एकम् उदाहरणं। तत्र अन्तोदात्तः भवति। तत्र अन्तोदात्तः भवति। अन्तोदात्तत्वं दर्शयितुमेव तत्र अन्तोदात्तत्वं दर्शयितुं सूत्रे तत्र दत्तमस्ति। उदाहरणाय वधेन दस्युम् इति ऋग्मन्त्रस्य भागः तत्र दत्तः अस्ति। इति वधः इति रूपं भवति।
इति एकः विषयः। अपरः विषयः यदि एतस्मात् खञ्जप्रत्ययः भवति इति चिन्तयतु। अनुधातोः खञ्जप्रत्ययः भवति चेत् तस्मात् खञ्जप्रत्ययः भवति चेदपि आ एव भवति, तत्र संशयः नास्ति। अनु भवति चेत् खञ्जप्रत्ययः भवति। खञ्जप्रत्ययपक्षे तु एतत् न भवति। किं भवति तत्र? वधादेशः न भवति। तस्मात् वयं हलन्त पुल्लिङ्गप्रकरणे वयं पठितवन्तः। हो हन्तेर्निन्नेषु इति सूत्रमस्ति। एतत् सूत्रम् अस्माभिः पठितमस्ति। सूत्रमस्ति हो हन्तेः ञिणिन्नेषु इति सूत्रम्। हो हन्तेः ञिणिन्नेषु इति सूत्रेण तत्र धातोः हकारस्य कुत्वं भवति। धातोः हकारस्य कुत्वं भवति। हकारस्य कुत्वं भवति चेत् खकारः भवति। एवं अन् खञ् अनुधातोः हकारस्य स्थाने हो हन्तेः ञिन्नेषु इति सूत्रं भवन्तः अनन्तरं तद् द्रष्टुं शक्नुवन्ति। तेन सूत्रेण अत्र हकारस्य स्थाने कुत्वे खकारः भवति। इतोपि एक सूत्रमस्ति। तत्र नकारस्य किं भवति? नकारस्य स्थाने हनस्तो अचिन्नलोः इति एकं सूत्रम्। हनस्तो अचिन्नलोः इति एकं सूत्रमस्ति। एतेन सूत्रेण नकारस्य स्थाने तकारादेशः भवति। तत्र पश्यतु, हनः तकारादेशः भवति नीति नीति प्रत्यये परतः चिन्नलो इति सूत्रं। तत्र एतदस्ति, एतावदेव अस्माभिः द्रष्टव्यम्। तकारादेशः भवति कस्य? हनः नकारस्य तकारादेशः भवति। अन्तेः तकारादेशः अन्तादेशः भवति। चिन्निलौ इति अचिन्निलौ इति भवति। तत्र अचिन्नलोः तत्र चकारः इत् भवति। चित्त अनन्तरं नित् निल् इति नल् इति एतयोः परयोः एतत् न भवति। अस्तु नाम तत् स विषयः भिन्नः। इदानीं पश्यामः वयं। तर्हि अत्र अनेन सूत्रेण किं भवति? अनेन सूत्रेण किं भवति? नकारस्य स्थाने कः आदेशः भवति? तकारादेशः भवति। तर्हि एवं खञ्जप्रत्ययः अस्ति, नित् अस्ति, अत उपधायाः इति सूत्रेण तत्र उपधा वृद्धि आ त आ इति भवति। मिलित्वा घात इति भवति। तस्मात् सुप्रत्ययः प्रथमा एकवचने ऋत्वे विसर्गे घातः इति रूपं भवति। इति प्रक्रिया अस्ति। सूत्रद्वयम् अस्माभिः विशेषतया अत्र स्मर्तव्यं। हो हन्तेर्निन्नेषु इति सूत्रं। हो हन्तेर्निन्नेषु इति सूत्रं स्मर्तव्यम्। अनन्तरं किं सूत्रं? हनस्तो अचिन्नलोः। हनस्तो अचिन्नलोः इति सूत्रेण तत्र हनः नकारस्य तकारादेशः भवति इत्यर्थः। एवं पुनः अतो उपधायाः इति वृत्ति। तर्हि खात् अ खात इति तत्र तस्य प्रक्रिया भवति। एवं शब्दद्वयम् अत्र निष्पद्यते। एकं तु वधः इति शब्दः हनुधातोः अप्पु प्रत्यये परे, अनन्तरं हनुधातोः खञ्जप्रत्यये परे घातः इति एवं रूपद्वयं तत्र निष्पद्यते इति तस्य विवरणमस्ति। एतावदस्ति तस्य विवरणं। ततः वयम् अग्रे गन्तुं शक्नुमः। तत्र अग्रिमः विषयः तत्र अस्ति। अग्रिमं सूत्रं मूर्तौ खनः इति अग्रिमं सूत्रं। मूर्तौ खनः एतत् सूत्रमस्ति। तत्र एवं एकक्षणम्
मूर्तौ खनः इति अस्ति। तत्र शब्दद्वयं, मूर्तौ इति एकः शब्दः, खनः इति अपरः शब्दः। मूर्तौ इति सप्तमी एकवचनं, खनः इति प्रथमा एकवचनम्। अप् प्रत्ययः अनुवर्तते। अप् खनः कृत्, हन् धातोः एव विषयः भवति। तत्र एवमस्ति। मूर्तिः इत्युक्ते तत्र काठिन्यम् इत्यर्थः। मूर्तिः इति अत्र अर्थः काठिन्यम् इत्यर्थे मूर्तिशब्दस्य प्रयोगः कृतः। मूर्तिः काठिन्यम् इति विशेषार्थः। मूर्तौ अभिधेयायाम् इति। मूर्ति इति काठिन्यम् इति अर्थः। यत्र यत्र भवति अत्र कठिनता भवति, मूर्तिमद्भावः इति वयं वदामः खलु। मूर्तिमद्भावः इत्युक्ते यदा यदा तस्य कठिनता भवति, यदा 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 एवम् अस्ति, अभ्रघनः इति प्रयोगः। अभ्रघनः इत्युक्ते मेघानां घनीभूता अवस्था इत्यर्थः। मूर्ति इति घनीभूतः इत्यर्थे तत्र भवति। तत्र खनः इति शब्दः भवति। तत्र मूर्ति काठिन्ये अर्थे विवक्षिते, अर्थात मूर्ति इति अर्थे विवक्षिते। मूर्ति अर्थे इत्युक्ते काठिन्ये अर्थे विवक्षिते। हन् धातोः अप् प्रत्ययः भवति। धातोः स्थाने खन आदेशः अपि भवति। घनीभूतः इति शब्दः प्रसिद्धः अस्ति। घनीभूतः इति वयं वदामः। तत्र एवमस्ति। तत्र पश्यतु, घन आदेशः भवति। किं किं भवति इत्युक्तं, हन् धातोः अप् प्रत्ययः भवति। मूर्तौ अभिधेयायां हन्तेः अप् प्रत्ययः भवति, घन आदेशः भवति। यदा यदा वयं जानीमः, यदा दुग्धं स्थापयामः रात्रौ दधि कर्तुं, तर्हि प्रातःकाले तत्र दधि एवं कठिनतां भवति। तत्र सा कठिनता अत्र विवक्षिता अस्ति। अर्थात् दधिघनः इति। दधिघनः इति तत्र दध्नः घनीभूता अवस्था इत्यर्थः। दधिघनः इति। तत्र एवमस्ति। तर्हि तत्र घनादेशः च भवति इति उक्तं। तत्र घनीभूतावस्था अस्ति। तत्र अवस्थां दर्शयति। तत्र अवस्थाविशेषः, काठिन्य अवस्थामेव तत्र, काठिन्य अवस्था एव तत्र विवक्षा अस्ति। अभ्रघनः इत्युक्ते अभ्राणां मेघानां घनीभूता अवस्था इति तस्य अर्थः। कश्चन धर्मः तत्र विवक्षितः अस्ति। अयं धर्मः विवक्षितः अस्ति। अभ्रघनः इति एकः धर्मः, दधिघनः इति एकः धर्मः तत्र विवक्षितः अस्ति। तस्य किञ्चित् इतोपि विवरणं कुर्मः। ततः पूर्वं प्रथमं वयं शब्दस्य व्युत्पत्तिं पश्यामः। तत्रापि हन् धातुः अस्ति, अप्रत्ययः अस्ति। हन् धातोः स्थाने तत्र किं भवति, खन आदेशः भवति इति उक्तम्। अप् प्रत्ययः, धातोः स्थाने किं भवति, धातोः स्थाने खन आदेशः। खन आदेशः भवति चेत् एवं भवति, इति भवति। तर्हि तत्र मिलित्वा किं खन इति भवति। अभ्रस्य खन इति समासः। अभ्रस्य खनः इति समासः। तत्र समासो भूत्वा तत्र किं भवति, अभ्रघन एवं भवति। अभ्रघन इति भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे अभ्रघनः इति रूपं भवति। तत्पुरुषः अभ्रस्य, यदा अत्र तु भवत्येव अभ्रस्य खनः इति। अत्र अभ्रस्य खनः सुप्रत्ययरुक्ते विसर्गे खनः।
अभ्रस्य घनः अभ्रघनः इति तत्र सिद्धं भवति। अभ्रस्य घनः अभ्रघनः अर्थात् मेघानां घनीभूत अवस्था इत्यर्थः। अभ्रघनः इत्युक्ते मेघानां घनीभूत अवस्था इत्यर्थः। इति एकम् अस्ति। तर्हि अवस्था इति विषयः, धर्मः अत्र विषयः। यदि अवस्था अत्र विषयः भवति चेत् तत्र एकः प्रश्नः। तर्हि अत्र कश्चन प्रश्नः अस्ति। प्रश्नः एवमस्ति, अत्र अस्ति वा इति पश्यामः। तत्र प्रश्नः अस्ति, कथं सैन्धवघनमानय इति प्रयोगः भवति इति एकः प्रश्नः। अत्र प्रश्नः कथम् एवं प्रयोगः भवति, एतत् प्रयोगस्य कथं तत्र योग्यता भवति प्रयोगस्य। सैन्धवघनमानय इति प्रश्नः। आनय इति वाक्यं। सैन्धवघनम् इत्युक्ते अवस्था अस्ति खलु, धर्मः अस्ति खलु। धर्मं कथम् आनयितुं शक्यते? मूर्ति आनयितुं शक्नोति, धर्मी आनयितुं शक्नोति। यदा यदा वयं जानीमः, यदा शुक्लः इति वर्णः, शुक्लः इति वर्णः, शुक्लमानय इति प्रयोगं कुर्मः चेत् कथम् आनयितुं शक्यते? कारणं तद् अमूर्तमस्ति खलु। कारणं सः एकः धर्मः, एकः गुणः, तद् आनयितुं न शक्यते। तर्हि कथं प्रयोगः योग्यः? सैन्धवघनमानय। सैन्धवघनम् इत्यस्य कः अर्थः? सैन्धवस्य घनीभूत अवस्था इत्यर्थः। सैन्धवघनम् इत्युक्ते सैन्धवस्य लवणस्य, सैन्धवं नाम लवणं, लवणस्य घनीभूत अवस्था। ताम् अवस्थां कथम् आनयितुं शक्यते? तर्हि स प्रयोगः कथं भवति? कारणं तत्र मूर्तिः नास्ति, अवस्था अस्ति। तर्हि तस्य उत्तरं वदति, तत्र लक्षणया अर्थः स्वीकरणीयः। तत्र लक्षणया अर्थः स्वीकरणीयः। लक्षणया नाम तद् आनयितुं न शक्यते, तर्हि अर्थस्य बाधा भवति। मुख्य अर्थस्य बाधा यत्र भवति तत्र लक्षणा प्रवर्तते, लक्ष्यार्थः स्वीकरणीयः। तत्र धर्मशब्देन तत्र किं करणीयमस्ति? धर्मी लक्ष्यते। कारणं तं धर्मम् आनयितुं न शक्यते, तस्मात् तस्य धर्मः कस्मिन् अस्ति? सैन्धवे अस्ति। तस्मात् सः सैन्धवम् आनय इति अर्थः स्वीकरणीयः। यदा गङ्गायां घोषः इव, यदा मुख्यार्थस्य यदा बाधा भवति तदा लक्ष्यार्थः गम्यते, लक्ष्यार्थः स्वीकरणीयः। यदा वयं जानीमः, प्रसिद्धम् उदाहरणमस्ति गङ्गायां घोषः इति। गङ्गायां घोषः इति, गङ्गा तु नदीप्रवाहात्मिका, तत्र घोषः तु भवितुं न अर्हति, तत्र कुटीराणां निर्माणं भवितुं न अर्हति। तर्हि तस्य आशयः कः? गङ्गातीरे इत्यर्थः स्वीकरणीयः। एवमेवम् अत्र सैन्धवघनमानय इत्युक्ते, सैन्धवघनमानय इति घनं तु अवस्था अस्ति, तम् अवस्थां तु धर्मः अस्ति, तं धर्मं तु आनयितुं न शक्नोति विना धर्मी। तर्हि एवं तस्य आशयः, तत्र धर्मशब्देन धर्मी लक्ष्यते इति उक्तं। तत्र धर्मशब्देन धर्मी लक्ष्यते इति तत्र सैन्धव काठिन्यस्य आनयन अन्वय असंभवादिति भावः। कथम् इति प्रश्नः। किमर्थं? सैन्धव काठिन्यमस्ति तत्। सैन्धवघनम् इत्युक्ते सैन्धवस्य काठिन्यं। काठिन्यम् आनयितुं न शक्नोति, काठिन्यम् आनयितुं न शक्नोति। कारणं काठिन्यमिति गुणः अमूर्तः। सैन्धव काठिन्यस्य आनयनस्य तत्र अन्वयः एव न भवति। अन्वय असंभवादिति भावः तत्र समाधत्ते। तस्य उत्तरं वदति धर्मशब्देन इति। धर्मशब्देन धर्मी तत्र लक्ष्यते इति लक्ष्यार्थः तत्र स्वीकरणीयः इति तस्य आशयः। पश्यतु, मूर्तौ घनः इति सूत्रं। मूर्तिः काठिन्यं तस्मिन्नभिधेये हन्तेः अप् स्यात्, घनश्च आदेशः। अभ्रघनः कथं सैन्धवघनमानय इति धर्मशब्देन धर्मी
लक्ष्यते इति सूत्रार्थः। इति एतावत् एतस्य सूत्रस्य विवरणमस्ति। अग्रे गच्छामः। अन्तर्घनो देशे इति अग्रिमं सूत्रम्। अन्तर्घनो देशे। अन्तर्घनो देशे इति अग्रिमं सूत्रं। तत्र एवमस्ति, अन्तर्घनः इति कस्यचित् देशविशेषस्य अर्थ देशवाचकशब्दः। अन्तर्घनो देशे, अन्तर्घनः प्रथमा एकवचनं, देशे इति अन्तः पूर्वात् हन्तेः अप्पु प्रत्ययः भवति, खनादेशश्च भवति, देशे अभिधेये चेत् कस्यचित् देशस्य संज्ञा। यदा तत्र दत्तमस्ति वाहीकग्रामविशेषस्य संज्ञा इयं वाहीकदेशः, पुरातनकालस्य कश्चन देशविशेषः। तत्र वाहीकदेशे अन्तर्भूतः कश्चन ग्रामः, तदेव वाहीकग्रामविशेषः। तस्य नाम अस्ति किम्? अन्तर्घनः इति तस्य नाम। एकस्य ग्रामस्य नाम अस्ति अन्तर्घनः। अन्तःपूर्व हन् धातु, ततः सा शब्दः निष्पन्नः। अन्तर्घनः सप्नीभूतः वाहीकेषु देशविशेषम् उच्यते। यदा एक प्रदेशः, तत्र भिन्न नाम्नः ग्रामाः भवन्ति। यदा एक महान् प्रदेशः, तस्य अन्तर्गत भिन्न प्रदेशाः भवन्ति। इदानीं नगरमस्ति, एकनगरस्य अन्तः भिन्न प्रदेशाः भवन्ति। एवमेव वाहीकः इति देशः, तस्य अन्तः कश्चन ग्रामः अस्ति अन्तर्घनः इति। तर्हि अस्य शब्दस्य व्युत्पत्तिः एवमस्ति, अन्तः इति पूर्वपदं, हन् इति धातु, तस्मात् अप्पु प्रत्ययः एवं तत्र भवति। तत्र अन्तर् इति अस्ति, अन्तर् पूर्वक, अन्तः इति अन्तर् पूर्वक हन् धातुः अस्ति। एवं भवति, अन्तर् इति भवति, तस्मात् एवं हन् धातुः भवति। तस्मात् अनेन सूत्रेण अप्पु प्रत्ययः भवति, खन आदेशः च भवति। तर्हि अन्तर् इति भवति, तदनन्तरं घन इति भवति, मिलित्वा अन्तर्घन। एवं भवति। अन्तर्घन इति ग्रामस्य नाम, तस्मात् सुप्रत्ययरुत्वे विसर्गे अन्तर्घनः इति शब्दः भवति। अन्तर्घनः इति रूपं तत्र सिद्धं भवति इति। कुत्रचित् अन्तर्घनः इति पाठान्तरमपि अस्ति। तत्र आचार्यः कथयति, पश्यतु, अन्तर्घनः इति पाठान्तरमपि अस्ति। अन्तर्घनः इति तत्र नत्वं निपात्यते। वस्तुतः नकारस्य नत्वं तत्र भवितुं नार्हति, तत्र नत्वं निपात्यते। एवमेव तत्र अन्तर्घनः इति पाठभेदः नत्वयुक्तमस्ति। तत्र वस्तुतः नत्वं भवितुमर्हति। तत्र एकं सूत्रमस्ति खलु, पूर्वपदा संज्ञायाम् अगः इति एकं सूत्रमस्ति, नत्वविधायकं सूत्रम्। अन्तर्घनः इत्यत्र वस्तुतः नत्व अभावः निपात्यते इति वक्तव्यं भवति। किमस्ति, अहं वदामि, अत्र अन्तर्घनः अस्ति, अन्तर्घनः इत्यत्र नकारस्य नत्वं भवति। केन सूत्रेण? पूर्वपदा संज्ञायाम् अधः इति सूत्रेण। एतत् सूत्रमस्ति, कदाचित् भवन्तः पठितवन्तः स्युः। एकक्षणम्।
पूर्वपद एतत् सूत्रमस्ति पश्यतु संज्ञा अस्ति खलु अयं संज्ञा अस्ति तर्हि समस्तपदस्य पूर्वपदे स्थिताभ्यां रेफ षकाराभ्याम् उत्तरपदस्थस्य नकारस्य संज्ञायाः विषये नकारादेशः भवति इति सूत्रार्थः समस्तपदस्य पूर्वे स्थिताभ्यां रेफ षकाराभ्याम् इति अस्ति समस्तविषये किमस्ति समस्तपदस्य पूर्वपदे समस्तपदं पूर्वपदे अन्तर् इति रेफः अस्ति तर्हि उत्तरपदस्य नकारस्य किं भवति नकारादेशः भवति तस्मिन् विषये संज्ञा विषये अत्र संज्ञा अस्ति देशस्य संज्ञा अस्ति अन्तर्घनः इति एकस्य ग्रामस्य नाम अस्ति अनन्तरं तत्र एकम् उभयोः पदयोः मध्ये गकारस्य व्यवधानम् अस्ति तत्र नत्वं न दृश्यते इति एकः व्यावृत्तिरपि अस्ति सा विषयः अत्र अप्लिकेबल् नास्ति कारण एतयोः द्वयोः पदयोः मध्ये यदि गकारः भवति गकारः मध्ये भवति चेत् तत्र तु न भवति तर्हि एवं यदि संज्ञा विषये अस्ति एतद् वयं तत्र पठितवन्तः स्त्रीप्रत्ययप्रकरणसन्दर्भे वयं पठितवन्तः शूर्पणखा इति रूपमस्ति शूर्पणखा इति संज्ञा शूर्पाणि इव नखानि यस्याः सा शूर्पणखा तत्रापि एवमेव अस्ति तत्र शूर्प इति अनन्तरं तत्र रेफः अस्ति तदनन्तरं नकारस्य नकारादेशः भवति तत्र संज्ञा विषयः इति तर्हि एतेन नियमेन अत्र वस्तुतः नकारस्य स्थाने नकारः भवितुम् अर्हति परन्तु तस्य नत्वस्य अभावः निपात्यते तत्र नत्वस्य अभावः निपात्यते नत्वं न भवति नत्वस्य अभावः निपात्यते इति एकः पक्षः परन्तु पाठान्तरे अन्तर्घणः इत्यपि रूपमस्ति तत्र एवम् अन्तर्घण इत्यपि तत्र नत्वविधायक नत्वप्राप्ति अनन्तरम् अन्तर्घण अन्तर्घणः इत्यपि रूपमस्ति तत्र पूर्वपदात् संज्ञायाम् अकः इति नत्वम् अस्ति अन्तर्घनः इत्यत्र नत्वनिषेधः निपात्यते कारण तत्र सूत्रं नास्ति नत्वनिषेधाय सूत्रं नास्ति तस्मात् किं ज्ञातव्यं नत्वनिषेधः नत्वनिषेधः निपात्यते नत्वाभावः एवं पाठान्तरम् अन्तर्घनः इत्यपि ग्रामस्य नाम अस्ति अन्तर्घणः इत्यपि ग्रामस्य नाम अस्ति एवं रूपद्वयम् अन्तर्घनः अन्तर्घणः इति अन्तिमं सूत्रम् एतावदेव एतस्य विवरणमस्ति अगारैकदेशे प्रघणप्रघाणश्च इति अग्रिमं सूत्रम् अगारैकदेशे प्रघणः प्रघाणश्च विषयः समानः हन् धातोः एव विषयः चलति अगारैकदेशः अगारः नाम भवनम् अगारः नाम भवनम् इत्यर्थः निवासस्थानं भवनम् इत्यर्थः अगारः अगारैकदेशः अगारैकदेशः तत्र प्रघणः द्वारैकदेशे द्वौ प्रकोष्ठौ अलिन्दौ इत्युच्यते तत्र द्वारैकदेशः इति तत्र एवमस्ति यदा वयं वदामः वयम् एकस्य भवनस्य मुख्यद्वारस्य एकस्मिन् पार्श्वे रूम् प्रकोष्ठद्वयम् तत्र एकः प्रकोष्ठः अन्तः एकः प्रकोष्ठः बहिः इति मुख्यद्वारं तस्य
मुख्यद्वारस्य एकस्मिन् पार्श्वे यदा पुरातन भवननिर्माणपद्धतिः अस्ति तदाधारेण एकः प्रकोष्ठः बहिः एकः प्रकोष्ठः अन्तः भवति। तदर्थं तत्र यः बहिः यः प्रकोष्ठः अस्ति तस्य प्रकोष्ठस्य नाम अस्ति प्रघणः अथवा प्रघाणः इति। तदेव द्वारैकदेशे द्वौ प्रकोष्ठौ अलिन्दौ आभ्यन्तरः बाह्यश्च तत्र यदा द्वारैकदेशे द्वारस्य एकदेशे एकस्मिन् पार्श्वे द्वौ प्रकोष्ठौ अलिन्दौ इति उच्यते। तत्र एक संज्ञा अस्ति तत्र गृहस्य तादृश अलिन्द इति एक प्रदेशः तत्र प्रकोष्ठद्वयम् एकं तु बहिः एकं तु अन्तः आभ्यन्तरो बाह्यश्च। तत्र बाह्यप्रकोष्ठः यः बाह्यप्रकोष्ठः भवति बाह्ये प्रकोष्ठे अर्थे अयं शब्दः निपातनमिदं। तत्र किमर्थम् इत्युक्ते तत्र बाह्यप्रकोष्ठम् आगत्य पादं सर्वं सम्यक् यदा पादे धूलिः वा मृत्तिका वा यत्किमपि अस्ति तत्र पादं सर्वं सम्यक् कृत्वा अन्तः प्रविशति। तदेव तत्र उक्तं प्रविशद्भिः जनैः पादैः प्रकर्षेण हन्यते इति प्रघणः अथवा प्रघाणः इति तत्र तस्य विवरणमस्ति। कारण तत्र यदा वयं गृहस्य अन्तः गच्छामः तर्हि बहिरागत्य किं कुर्मः वयम् एकवारं पादैः हन्यते इत्युक्ते पादः एकवारं भूमौ सम्यक् स्थापयति द्वित्रिवारं तत्र हन्यते पादः तर्हि तत्र मृत्तिका वा यत्किमपि अस्ति तत्र निर्गच्छति। तदनन्तरं वयम् अन्तः गच्छामः। तर्हि प्रथमप्रकोष्ठे प्रतिप्रकोष्ठं पुरतः गत्वा एवं न क्रियते। तद् यत्र प्रथमप्रकोष्ठः भवति प्रथमप्रकोष्ठस्य पुरतः एतत् क्रियते अन्यत्र न। यदा गृहस्य अन्तः प्रविश्य सर्वेषां प्रकोष्ठानां पुरतः एवं न भवति। तर्हि तस्मात् प्रथमप्रकोष्ठस्य एवं नाम अस्ति प्रघणः अथवा प्रघाणः इति। प्रविशद्भिः जनैः पादैः प्रकर्षेण हन्यते इति प्रघणः प्रघाणः कर्मणि अप्पु प्रत्ययः विकल्पेन वृद्धि भवति। प्रघणः इत्यपि रूपमस्ति प्रघाणः इत्यपि रूपमस्ति। तत्र रूपद्वयं तत्र निपातितमस्ति। तत्र प्रघणः अनन्तरं प्रघाणः इति रूपद्वयं प्रापूर्वक हन् धातोः तत्र अगारैकदेशे प्रघणः प्रघाणश्च इति सूत्रेण कर्मणि अप्पु प्रत्ययः भवति धातोः खन आदेशः भवति। एतदेव किमपि अस्ति अन्तर् इत्यस्य स्थाने किं भवति अन्तर् इत्यस्य स्थाने कः एतद् भवति प्र इति भवति तावदेव। अन्यत् प्र भवति अनन्तरं प्रखन इति भवति एवं भवति प्रखन इति भवति। तत्र नकारस्य नकारादेशः भवति। नकारस्य नकार संज्ञा अस्ति नकारस्य नकारादेशे किं भवति प्रघण इति भवति। एवम् एकः शब्दः प्रघण इति एकः शब्दः प्रघणः। तत्र पक्षे वृद्धिः विकल्पेन वृद्धिः भवति। विकल्पेन वृद्धिः भवति चेत् प्रथमशब्द निपातनात् वृद्धिः अस्ति निपातितवृद्धिः अस्ति तत्रापि प्रघणः इति भवति प्रघाणः। प्रघाणः इति भवति। एवं रूपद्वयं तत्र प्रघणः प्रघाणः इति भवति। इतोपि एवमेव विषयः अनुवर्तते। हन् धातोः एव विषयः भवति। उद्घनो अत्याधानम् इति अग्रिमं सूत्रम्। उद्घनो अत्याधानम् इति उद्घनो अत्याधानम् उद्घनः अत्याधानम्
इति द्विपदं सूत्रम्। उद्घनः अत्याधानम्। अति अत्याधानम् इति शब्दः अस्ति अत्र। अत्याधानम् अत्याधानम् इत्युक्ते अति अति इत्युक्ते उपरि इत्यर्थः। अति उपरि आधीयन्ते अस्मिन् इति अत्याधानम् इत्यर्थः। उपरि स्थापयति इत्यर्थः। किमपि उपरि स्थापयति इत्यर्थे अत्याधानम् इति भवति। अत्याधानार्थः उपरि स्थापयति इत्यर्थः। अति इत्यस्य तत्र उपरि इत्यर्थः स्वीक्रियते। उपरि आधीयन्ते अस्मि इति अत्याधानम् तत्र अस्ति। उक्त उपसर्गपूर्वक अनुधातोः विषयः। अप्पु प्रत्ययः अनुवर्तते, हन इति अनुवर्तते, कृत् इति अनुवर्तते। अप्प हन कृत् अनुवर्तते। उदघन इति भवति। किं भवति? उद्घनः इति सूत्रार्थः एवं भवति। अत्याधाने अर्थे उत्पूर्वक हन धातोः अप्पु प्रत्ययः धातोः स्थाने खन आदेशः च निपात्यते इत्यर्थः। उद्घनः इति। यदा एवमस्ति, भवन्तः जानन्ति, यदा गृहे भवतां गृहे कार्पेण्टर् इति तक्षः यदा कार्यं करोति तर्हि एकस्य काष्ठस्य किमपि तक्षकार्यं करणीयम् इति चिन्तयतु। यदा किमपि निर्माणं करणीयं तर्हि एकस्मिन् काष्ठे किमपि करणीयं चेत् सः किं करोति? अधः एकम् अपरं काष्ठं स्थापयित्वा तस्य उपरि यत्र कार्यं करणीयं तत् काष्ठं स्थापयित्वा कार्यं करोति। तर्हि तत्र यस्मिन् काष्ठे अन्यानि काष्ठानि स्थापयित्वा तक्ष्यन्ते तस्य नाम अस्ति उद्घनः इति। तस्य नाम उद्घनः इति। तदेव पश्यतु, अत्र दत्तमस्ति, भवन्तः पश्यन्तु। यस्मिन् काष्ठे अन्यानि काष्ठानि स्थापयित्वा तक्ष्यन्ते, तक्षकार्यं करोति, यदा कार्पेण्ट्री तत् करोति तर्हि तद् अधः यद् स्थापयति तस्य नाम अस्ति उद्घनः इति। अधिकरणे अर्थे अप् अस्ति। अत्र अधिकरणार्थे अस्ति। एकस्य काष्ठस्य उपरि अपरं काष्ठं स्थापयित्वा कार्यं करोति, तक्षकार्यं करोति। तर्हि अधः यत् काष्ठं स्थापयति तस्य नाम अस्ति उद्घनः इति। उद्घनः इति तस्य नाम भवति। अर्थः ज्ञातः स्यात् इदानीं। तदेव अत्याधानम् उपरि स्थापनम् इति। उपरि स्थापयति खलु, तस्य अधः यत् काष्ठमस्ति तस्य उपरि अन्यत् काष्ठं स्थापयित्वा कार्यं करोति। तस्मात् अधः यत् काष्ठमस्ति तस्य नाम अस्ति किम्? उद्घनः इति। अधिकरणोऽयम् इति उक्तम्। उद उपसर्गपूर्वक हन् धातु किं भवति? एवमेव भवति। हन् धातु उद उपसर्गपूर्वक हन् धातु भवति चेत् किं भवति? उद एव भवति। उद्घन इति उदघन इति भवति। उत उपसर्गपूर्वक हन् धातु तत्र जस्त्वं भवति। जस्त्वं भूत्वा उद्घनः इति एवं तत्र प्रयोगः भवति। उद्घन इति भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे उद्घनः इति तत्र रूपं भवति। एतदेव एतत् तत्र पश्यामः बालमनोरमायां। पश्यतु, अत्याधानं वाच्यं चेत् उत्पूर्वात् हन्तेः अप् स्यात्। तस्य घत्वे च उद्घन इति निपात्यते इत्यर्थः। घन इति एतावदस्ति।
एतत् तस्य विवरणम् एतेन सह एतत् सूत्रमत्र समाप्तम् एतावदेव अस्ति एतस्य वयम् इदानीम् अत्र तिष्ठामः श्वः वयं पुनः मिलामः अग्रिमसूत्रेण सह शान्तिमन्त्रेणालं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भवन्तु दुःखभोगभवे। ॐ शान्ति शान्ति शान्तिः।